वर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं दिव्यलिङ्गामश्वं पुरुषाणहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीं वक्वये श्रीर्मा देवी दुषतां कांसोऽस्मिनां हिरण्यप्राकारामाद्रां ज्वलन्तीं दृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां यो वक्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टां दारां तां अग्निमीं शतमहं प्रपद्ये लक्ष्मीर्वेश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च वाक्या अलक्ष्मीः वै त्वां देवसखकीर्तिश्रमणा सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुदमे गृहात् निधत्वारान्धुरादर्शानित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपत्वये श्रियं श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममागोदिं वाचः सत्यमशीमहि पशूनागुं रूपमन्नस्य मयि श्रीश्रयतां विशः कर्तमेण प्रदा भूतामयि सम्भवकर्तमा प्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि दिग्भीत वसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यःकर्णीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वानो विन्देयं पुरुषानहम् यश्रुतिप्रयतो भूत्वा दुर्यादः समन्वहं प्रियः पञ्चदशच्छन्द श्रीकामस्तपदं जपेत् आनन्दः कर्दमश्रेव विश्रुताः अषडस्ते त्रयपुत्राः स्वयं श्रीदेवी देवता पद्मानने पद्म ऊरु पद्माक्षी पद्मसम्भवे त्वं भजस्व पद्मसौख्यं नभाम्यहम् अश्वदायि च गोदायि धनदायि महाधने धनं मे दुषतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यम् अस्त्यश्वानादिगोरधं प्रजानां भवसि माता आयुष्मन्तं प्रयोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरी चन्द्रसूर्याक्षि सर्वाभां श्रीमहालक्ष्मीमुपास्महे धनलक्ष्मी धनं धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वर्णं धनमश्नुते वैनमे यसोमं विभसोमं शिवपुत्रः सोमं धनस्य सोमिनो मह्यं ददामि सोमिनि अन्नोधोणसमाप्सर्यं भवन्ति कृतपुं